ब्रह्मा सहसीरिका पुरुषः सहस्राक्षः सहस्राक्षः सहस्रपाता स भूमिगुं सर्वतस्त्वा तिष्ठदशाङ्गुलं मा पुरुष एवेदगुं सर्वं जलभूतं यज भव्यम् उतामृतशेषानो यदन्नेनातिरोहति एतावान् स महिमातो ज्यायाश पूरुकः पादोस्य विश्वाभूतानि त्रिपादस्यामृतं त्रिपादोर्धौदयत्पुरुकः पादोषेह भवत्पुनः ततो व्यक्रामशासनानशने अभि ततो विराड जायत विराजो हरिपूरुकः सजातो अत्यर्चत पश्चात् भूमिमथो पुरः तस्माद्दिग्ना सर्वभूतः सम्प्रतं प्रखराज्यमापसु ताश्चक्रे वायव्यानारायणाज्ञाम्या च ये यत्पुरुकं व्यददो कतिधा व्यकल्पयन्नामुकं किमस्यासीत् किं बाहो किमूरुपादा उचेत् ब्राह्मणो सबकमासीत् बाहो राजन्यः कृतः ऊरु तद्यदस्य पद्भ्यङ्गुं शूद्रो अजायता चन्द्रमा मनसो जातचक्षुः सूर्यो अजायता श्रोत्राद्वायुष प्राणश्च मुखादग्निरजायताः नाभ्या आसीत् दन्तरिचगुं शीर्ष्णौ देवो संवर्ततां पद्भ्यां भूमिदिशः श्रोत्रा तथा लोकान् कल्पयन् यत्पुरुषेण हविषा देवा जग्निमतन्वतः वसन्तस्यासीदाजाङ्गिरिस्मित्वा शरदभिः सप्तास्या सन्पैधति सविधा कृताः तेन देवा अजयसागमिन्द्रः।